सादर जय सिया राम प्रिय दर्शकों, भगवान गणेश का यह अति अद्भुत एवं महाशक्तिशाली श्री गणेश हृदय कवच, जो साधक नित्य इस कवच का पाठ करता है या श्रवण करता है, भगवान गणेश उसके ऊपर प्रसन्न होते हैं एवं उसके जीवन में जो भी विघ्न होते हैं उन विघ्नों का नाश करते हैं तथा सदैव उसके जीवन में धन धान्य और उसके घर में सदैव पुत्र पौत्र आदि की बढ़ोतरी होती है। प्रातः काल, मध्याह्न काल एवं सायंकाल दिन में 3 बार इस स्तोत्र का पाठ करता है या श्रवण करता है, भगवान गणेश की कृपा से वह संपूर्ण दुर्लभ वस्तुओं को भी प्राप्त कर लेता है एवं संपूर्ण पापों से मुक्त हो जाता है। यहाँ तक कि वह मारण, मोहन, स्तंभन और उच्चाटन इन चारों विद्याओं में भी पारंगत हो जाता है। इसलिए संपूर्ण जीवन में जो भी विघ्न हैं या शत्रु हैं उन सभी का नाश करने के लिए नित्य इस स्तोत्र का पाठ करना चाहिए। आइए प्रारंभ करते हैं। उससे पूर्व यदि चैनल में नए हैं तो चैनल को सब्सक्राइब अवश्य कर लें। श्री गणेश हृदय कवचम नमस्तस्मै गणेशाय सर्वविघ्न विनाशिने कार्यारंभेषु सर्वेषु पूजितो यः सुरैरपि। पार्वती उवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोत्रिमिच्छामि कवचं यत्प्रकाशितम्। एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैतद्विधिवद्देव यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणुदेवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम्। एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदं यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति। त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ। भूतवेतालरक्षोभिर्ग्रहैश्चापि न बाध्यते। इदं कवचमज्ञात्वा यो जपेद गणनायकं न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः। गोपनीयं प्रयत्नेन नाजेयं यस्य कस्यचित् तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम्। एकाक्षरस्य मन्त्रस्य गणकश्चरशिरीरितः त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता। गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ध्यानं रक्ताम्भोजस्वरूपं लसदरुणसरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तं शक्त्या युक्तं गजास्यं प्रथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूर्णं सकलभयहरं विघ्नराजं नमामि। कवचं गणेशो मे शिरः पातु फालं पातु गजाननः। नेत्रे गणपतिः पातु गजकर्णः श्रुति मम।
कपोलवो गणनाथस्तु घ्राणो गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जीवां पातु गडक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कंठं पातु मदोत्कटा स्कन्धौ पातु गजस्कन्धो बाहू मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपति रुदरं मे महोदरः नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरु मे पातु कौमारं जानुनी च गणाधिपः जङ्घे जयप्रदः पातु गुल्फौ मे धूर्जटी प्रियः चरणौ दुर्जयः पातु सांगं मे गणनायकः अमोदो मे घृतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धिसो वामे विद्याधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः प्रतीचां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धिसो ईशान्यां ईशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागो क्षीरधवलः पातु निलयं पातु नित्यं गजाननः रात्रौ पातु गडक्रीडो सन्ध्ययो सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः सत्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनधान्यग्रहान् दारान् पुत्रान् पौत्रान् सखीस्तथा एकदन्तो श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठे नियतः शुचिः एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्यः दुर्लभमनोरथं तं तं प्राप्नोति सकलं षण्मासान्नात्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्यविचारणा सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपे मन्त्रमुत्तमं न वाच्यते स विघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवाद्धारयेदो नरः शुचिः एकबाहोऽसिनः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभं यो धारयेन्महेशानि
न विघ्नैरविभूयते। गणेश हृदयं नाम कवचं सर्वसिद्धिदं। पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता। न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित्। दातव्यं भक्तियुक्ताय गुरुदेव पराय च। इति श्रीरुद्रयामले पार्वती परमेश्वर संवादे श्रीगणेश हृदय कवचं सम्पूर्णम्। श्रीहरिद्रा गणेश कवचम्। श्रीगणेशाय नमः। ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये। पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि। सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः। गणाक्रीडो नेत्रयुगं नासायाङ्गणनायकः। गणक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा। विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि। गणानां नायकः पातु बाहुयुग्मं सदा मम। विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके। गजवक्त्रः कटिदेशे एकदन्तो नितम्बके। लम्बोदरः सदा पातु गुह्यदेशे ममारूढः। व्यालयज्ञोपवीति मां पातु पादयुगे सदा। जापकः सर्वदा पातु जानुजङ्घे गणाधिपः। हरिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः। य इदं प्रपठे नित्यं गणेशस्य महेश्वरी। कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं। सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं। सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं। सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं। ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः। पठनाद्धारणाद्देव नाशमायन्ति तत्क्षणात्। धनधान्यकरं देवी कवचं सुरपूजितं। समं नास्ति महेशानि त्रैलोक्ये कवचस्य च। आरिद्रस्य महादेवी विघ्नराजस्य भूतले। किमन्यैरसदालापैर्यत्रायुर्व्ययतामियात्। इति विश्वसारतन्त्रे हरिद्रा गणेश कवचं सम्पूर्णम्। श्रीगणपति स्तोत्रम्। सुवर्णवर्णसुन्दरं सितैकदन्तबन्धुरं। गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदं। चतुर्भुजं त्रिलोचनं भुजङ्गवोपवीतिनं। प्रफुल्लवारिजासनं भजामि सिन्धुराननं। किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं। प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रयष्टिकम्। प्रभातसूर्यसुन्दराम्बरद्वयप्रधारिणो। सरलहेमनूपुरं प्रशोभिताङ्घ्रिपङ्कजम्। सुवर्णदण्डमण्डिता प्रचण्डचारुचामरं।
ग्रहे प्रतीर्णसुन्दरं युगक्षणं प्रमोदिनं कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजेद्गजेन्द्ररूपिणं विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतिं गिरीशदर्शनेच्छया समर्पितं पराशया निरन्तरं सुरासुरैः सपुत्रवामलोचनैः महामखेष्टमेष्टकर्मसु भजामि तुन्दिलं मदौघलोधचञ्चलार्कमञ्जुकुञ्जितारमं प्रबोधचेतरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकं दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्त्रमादरात् पुत्री कलत्रस्वजने सुमैत्री पुमान् ममेदे कवरप्रसादात् इति श्रीमच्छङ्कराचार्यविरचितं गणपतिस्तोत्रं सम्पूर्णम्। अथ गणनायकाष्टकम्। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुसकलं मौलिं वन्देऽहं गणनायकं चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं कामरूपधरं देवं वन्देऽहं गणनायकं मूषकोत्तमम् आरुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकं गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकं यक्षकिन्नरगन्धर्व सिद्धविद्याधरैः सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मत्तं वन्देऽहं गणनायकम् सर्वविघ्नकरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम् गणाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत् इति गणनायकाष्टकं सम्पूर्णम्। संकष्टनाशन गणपति स्तोत्रम्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेद गणपतिस्तोत्रं
षड्भिर्मासैः फलं लभेत संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारद पुराणे संकष्टनाशन स्तोत्रम संपूर्णम्। ऋण विमोचन महागणपति स्तोत्रम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं ह्येकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये फालनेत्रं फालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं ऋणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः सनमासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति इति ऋणमोचन महागणपति स्तोत्रं संपूर्णम्। श्रीगणनायकाष्टकम् एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुशुकलामौलिं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मत्तं वन्देऽहं गणनायकं चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकं गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकं मूषकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकं यक्षकिन्नरगन्धर्व सिद्धविद्याधरैः सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं गणाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत् इति श्री गणनायकाष्टकं संपूर्णम्। पूरा वीडियो देखने के लिए धन्यवाद। यदि चैनल में नए हैं तो चैनल को सब्सक्राइब अवश्य करें, साथ ही बेल आइकन प्रेस करें
एवं कमेंट बॉक्स में अपनी राय अवश्य दें। मिलते हैं अगली वीडियो में, तब तक के लिए जय श्री कृष्ण, जय श्री राधे।